ने प्रदक्षिणा ओम वराद्यावति देवताभ्यो नमः प्रदक्षिणां समर्पयामि। हाथ जोड़ी भगवान की प्रार्थना कर देवानी। ह्रीं शिवना पृथ्वीनो भगवान रक्षरानि वेशनि जच्छानो सरमसप्रदाः। हाथ जोड़ी देवाना। वराद्यावति देवताभ्यो नमः वसुदेवानन्दगर्भासि शेषो शिवो परिशायिने अस्मिन् स्थाने महामायि विघ्नं रक्षत्वम्बिके। वराद्यावति देवताभ्यो नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। पाणी चमची भरी રાખવાની। એમાં 3 અર્ઘ્યો આપવાના છે। હું કહું ને ત્યારે ન્યાને ન્યા મૂકજે। હરિમ વસુદેવાનંતર્ગ મંદિર कारयाम यज्ञ त्वदुर्धम शुभलक्षणे गुरुणार्घ्य मया दत्तं प्रसन्ना शुभदा भव। ओम धराये नमः। इदमर्घ्यं दत्तं नमः। पाछું પાણી રાખવાનું। પછી એમાં ફૂલ ચંદન મૂકવાના। वसुदेनंद गर्भाशे शेषस्यो परिशायिने तव पृष्ठे ददाम्येत गृहाणार्घ्यं धरित्रे मे। ओम धराये नमः। इदमर्घ्यं दत्तं नमः। पाछું રાખવાનું। सर्वलक्षण संपन्न सर्वेश कमठाधिपः स्थातुं देहि गृहं कर्तृ गृहाणार्घ्यं नमस्तुते। ओम कुर्माय नमः। इदमर्घ्यं दत्तं नमः। पाछું રાખવાનું। हेमकुंद प्रतीकाश नागानंद महाफणिन् स्थानं देहि गृहं कर्तृ गृहाणार्घ्यं नमस्तुते। बस ओम अनंताय नमः। इदमर्घ्यं दत्तं नमः। पाछું રાખવાનું। वास्तुस्पते त्वमुत्तिष्ठ संसार स्थितिकारक गृहाणार्घ्यमत्तं गृहारंभायते नमः। ओम वास्तुपुरुषाय नमः। इदमर्घ्यं दत्तं नमः। पाणी રાખવાનું। અને એનો વરાદ્યાવતિ દેવતાः પૂજનેન વ્યથાલાભોપચારી પૂજન પ્રિયતા નમઃ। બસ હવે છે છે ને